ఓం శ్రీ లలితా పంచదశీ స్తోత్రం కళ్యాణవృష్టిభిరివామృతపూరితాభిర్లక్ష్మీ స్వయంవరన మంగళదీపికాభి సేవాభిరంభ తవ పాద సరోజమూలే నాకారి కిం మనసి భాగ్యవతాం జనానాం ఏతావదేవ స్పృహనీయమస్తే त्वद्वन्दनेषु च सलिलस्थगिते च नेत्रे सान्निध्यमज्जतरुणाम्बुजसोदरस्य त्वद्विग्रहस्य परया सुदया प्लुतस्य ईशत्वनामकलुषाः कति नाम सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूता एकः स एव जगति स्थिरः संस्थितास्ते पादयोस्तव सत्पत्प्रणतिं करोति लब्ध्वा सकृत्त्रिपुरसुन्दरी तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पभावसुभगाः खलु भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृते यमभटादिभयं विहाय दीप्यन्ति नन्दनवने सह लोकपालैः हन्तुं पुरामदिगलं परिपीयमाना क्रूरः कदं न भविता गरलस्य वेग न श्वासनाय यदि मातरिदं तवाद्दं देहस्य शश्वदमृतप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयो प्रणाम किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादवेषु कारुण्यवादिभिरम्ब भवात्कटाक्षैः आलोकय त्रिपुरसुन्दरि मामनादं त्वय्येन भक्तिभरितं चैबद्धतृष्णं हन्तेतरश्वपि मनांसि विधाय चान्या भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सस्वपि कटाक्षनिरीक्षणाना मालोकय त्रिपुरसुन्दरि मां कदाचित् सूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां किं नाम दुर्लभमिह त्रिपुरादिवासे माला किरीटमदवारनमाननीयां त्वां सेवते वसुमती स्वयमेव लक्ष्मी सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी तद्वीक्षितानि दुरिताहरणोज्जतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशोः परभैरवस्य पाशाङ्कुशैक्षवशरासन पुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवाद्दं तेजः परं बहुलकुङ्कुमपङ्कसोनं भास्वत्किरीटममृतांशुकरावतंसं
मज्जे त्रिकोणनिलयं परमामृतार्द्रं ह्रीङ्कारमेव तव नाम तदेव रूपं त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादे ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वया श्रीललिता पञ्चदशी स्तोत्रं समाप्तम्।